नारायण परब्रह्मा सर्वकारण कारणम् प्रपद्ये वेंकटे साख्यम् तदेव कवचम् मम सहस्रशीर्षा पुरुषो वेंकटेश शिरोवतु प्राणे सह प्राणनिलयः प्राणं रक्षतु मे हरिः आकाशराट् सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमः पायाद्देहं मे वेंकटेश्वरः सर्वत्र सर्वकार्येषु मम गाम्बाजानिरीश्वरः पालयेन्मामकं कर्म साफल्यं नः प्रयच्छतु या एतत् वज्रकवचमभेद्यं वेंकटेश्वरः सायं प्रातः पठे नित्यं मृत्युः तरति निर्भयः।